ओम महाकाली युताय नमः स्वाहा। शरीर में जो शिव की शक्ति है वो देह मध्य ओम लिंगाकाराय नमः स्वाहा। मूलाधार में मूलाधारे ओम स्वयंभुवे नमः स्वाहा। ओम कुंडलिनी शक्ति संस्थाय नमः स्वाहा। ओम स्वाधिष्ठाने ओम स्वयं विष्णवे नमः स्वाहा। ओम त्रैलोक्य पालकाय नमः स्वाहा। मणिपुर चक्र में ओम रुद्राय नमः स्वाहा। ओम सर्व संहारकाय नमः स्वाहा। अनाहत चक्र में ओम ईश्वराय नमः स्वाहा। ओम सर्वदेव सेविताय नमः स्वाहा। विशुद्ध चक्र में विशुद्धाश्रये षोडाचार्य ओम सदाशिवाय नमः स्वाहा। आज्ञा चक्र में ओम साक्षात शिवाय नमः स्वाहा। ओम चित्त रूपाय नमः स्वाहा। सहस्रार में सहस्रारे महापद में ओम त्रिकोण निलयांतकाराय नमः स्वाहा। निलयांतरे ओम बिंदु रूपाय नमः स्वाहा। ओम परमेश्वराय नमः।